विश्वं पुरुषं जगत् अभिभ्रदग्न आगहि श्रिया मा परिपादय दीपं ज्योतिपरब्रह्म दीपं सर्वतमोपहं दीपेन साध्यते सर्वं लक्ष्मीदीप नमोऽस्तु ते संध्यादीप नमोऽस्तु ते दीपदेवताभ्यो नमः पसुपो कुंकुम వేసి దీపాల దగ్గర गंधादिभिः सकलाराधनैस्वर्चितम् अस्तु पूजाकालः गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन् नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। शुभाभ्यां शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य नैऋतिप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे समस्तदेवता गोब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमाणेन प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीविश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तीकमासे कृष्णपक्षे द्वितीयस्योपरि तृतीयायां शुभतिथौ स्थिरवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्रीमान् गोत्रोद्भवस्य अमा మీరు మీ యొక్క గోత్రము మీ పేర్లు మీ మీరైతే సార్ మీ పత్ని పేరు మీ కొడుకుల పేర్లు మీ కుటుంబంలో ఉన్న వాళ్ళందరి పేర్లు చెప్పుకోండి సార్. కృష్ణమోహన్ వాళ్ళు చెప్పేసి మీ గోత్రము अस्माकं सहकुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं भक्ति ज्ञान वैराग्य योगानां निरंतर अभिवृद्धि अर्थं श्री परमेश्वर अनुग्रह कृपा कटाक्ष फलसिद्ध्यर्थं मम गृहे सर्वदा सर्वत्र दिग्विजयता सिद्ध्यर्थं मम गृहे महालक्ष्मी स्थिरनिवास सिद्ध्यर्थं मम गृहे धन धान्य कनक वस्तु वाहन इत्यादि सर्व विद शुभ फल अवाप्ति अर्थम मम गृहे
निवासीनां सर्व नवग्रह दोष परिहार द्वारा शुभ एकादश स्थान फल अवाप्ति अर्थम सर्वदा सर्वत्र दिग्विजयता सिद्ध्यर्थम मम इष्ट काम्यार्थ फल सिद्ध्यर्थम श्री परमेश्वरम उद्दिश्य श्री परमेश्वर प्रीत्यर्थम कार्तिक स्थिरवासर युक्तायां मम देवी श्री सांब सदाशिव देवता प्रीतिकरं स्थिरवासर अंगत्वेन श्री परमेश्वर षोडश उपचार पूजा सहित पंचामृत अभिषेचनम श्रीरुद्र अभिषेचनम अहम अन्योन्य ब्राह्मण सहायेन कारयिष्ये आदौ निर्विघ्नता परिसमाप्ति पर्यन्तं श्री महागणपति पूजाख्यम अहम करिष्ये। प्रयतवाणि शरणं प्रपद्ये स्वस्ति संवादे स्वभयन्नो अस्तु। मूले तत्र स्थितो ब्रह्मा मध्ये मातृणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो यजुर्वेदः सामवेदो ह्यथर्वणः अंगैष्टसहिताः सर्वे कलशामृतमाश्रिताः ओमा कलशे एषु धावति परित्रे परिशिच्यते उत्थैर्यज्ञेषु वर्धते। फलानि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानन्द सम्प्रोक्षयेत् अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तराणश्वन्वन्नोतिभिस्सेदसादनम् निशुसीद गणपते गणेशु त्वामाहुर्विप्रातमं कवीनाम् नरते त्वत्क्रियते किञ्चनारे महामर्कं माघवं चित्रमर्च श्रीमन्महागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचितसिंहासनं समर्पयामि श्रीमन्महागणाधिपतये नमः। पादयोः पाद्यं पाद्यं समर्पयामि श्रीमन्महागणाधिपतये नमः। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि श्रीमन्महागणाधिपतये नमः। मुखे शुद्ध आचमनीयं समर्पयामि स्नपयामि ओम आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्यवतमोरसस्तस्य भातयते हनः उषतीरिव मातरः तस्मा अरङ्गमामको यस्य क्षयाय जिन्वथ आपोचन यथाचनः। श्रीमहागणाधिपतये नमः। स्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि अभिवस्त्रा सुवसनान्यरुषाभिधेनोस्दुघा पूयमानः अभिचन्द्राभर्ता वेनो हिरण्याभ्यश्वा रथिनो देवसोमा। श्रीमहागणाधिपतये नमः। वस्त्रार्थं पुष्पाणि समर्पयामि आभरणार्थं पुष्पाणि समर्पयामि दिव्यश्रीचन्दनं समर्पयामि दिव्यश्रीचन्दनं समर्पयामि चन्दस्योपलङ्करणार्थं हरिद्राचूर्णं कुङ्कुमचूर्णं समर्पयामि आयानेते परायाने दूर्वारोहन्तु पुष्पिणीः हर्दाष्टा पुण्डरीकाणि समुद्रस्य गृहा इमे पुष्पाणि समर्पयामि पुष्पैः पूजयामि। ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूम्रकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः
ओम सर्वसिद्धिप्रदायकाय नमः श्रीमन्महागणाधिपतये नमः नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि परिमलपत्रपुष्पाक्षतानि समर्पयामि धूपः वनस्पत्युद्भवेद्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्रीमन्महागणाधिपतये नमः दिव्यधूपमाघ्रापयामि साज्यं त्रिमत्तिसंयुक्तं वह्निना योजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यं धिमिरापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकात् घोरात् दिव्यज्योतिर्नमोऽस्तु ते श्रीमन्महागणाधिपतये नमः साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि अथ नैवेद्यं कुर्यात् निशुसीद गणपते गणेषु त्वामाहुर्विप्रातमं कवीनां नरते त्वत्क्रियते किञ्चनारे महामर्कं माधवं चित्रमर्च श्रीमन्महागणाधिपतये नमः आनन्दमङ्गलनीराजनं दर्शयामि नीराजनान्तरं शुद्धाचमनीयं समर्पयामि रक्षान् गृह्णामि नीराजनान्तरं शुद्धाचमनीयं समर्पयामि रक्षान् गृह्णामि नमस्करोमि जय बोलो गणेशपति महाराज की जय ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् सुमुखश्चैकदन्तश्च गजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः फालचन्द्रो गजानन वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते ओम अंदर చెప్పండి सुमुखः एकदन्तश्च कपिलो गजकर्णिकः लंबोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुः गणाध्यक्षः फालचन्द्रो गजाननः षोडश इति नामानि यः पठेत् शृणुयादपि विद्या आरम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्व कार्येषु विघ्नः तस्य न जायते ओम गं गणपतये नमः ओम गं गणपतये नमः ओम गं गणपतये नमः
प्रार्थनापूर्वक नमस्कारान् समर्पयामि पूजान्ते चित्रमाच्छादयामि ताम्राभ्यां विजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकान्नारोहयामि गदानारोहयामि समस्त राजोपचार भक्त्योपचार शक्त्योपचार पूजा समर्पयामि यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णकार्याति सद्यो वन्दे तमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु ते अनया ध्यानावाहनादिषोडशोपचार पूजया भगवान् सर्वात्मकः श्रीमहागणाधिपतिः सुप्रीतः सुप्रसन्नो वरदो भूत्वा उत्तरे शुभकर्मण्य विघ्नमस्मृति भवन्तो ब्रुवन्तु उत्तरे शुभकर्मण्य विघ्नमस्तु ओम यज्ञेन यज्ञमयेन्द्र देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्य चन्ते यत्र पूर्वे साध्याः सन्ति देवाः श्रीमहागणाधिपतिं यथास्थानमुद्वासयामि शुभार्थं क्षेमाय पुनरागमनाय च पूर्वसङ्कल्पितप्रकारेण श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् साम श्री सदाशिव प्रीत्यर्थम सर्वापन्निवृत्त्यर्थम सर्वेषां दिग्विजयता सिद्ध्यर्थम श्री परमेश्वरमुद्दिश्य श्री परमेश्वर प्रीतिकरं रुद्राभिषेचनाख्यं कर्म करिष्ये। श्री रुद्राय नमः। ओम सद्योजातं प्रपद्यामि आवाहयामि ओम सद्योजाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। तद्रुद्राय प्रचेतसे मे धुष्टमाय तव्यसे वोचे मशन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। तमुष्टु हि यस्मिषुः सुधन्वायो विश्वस्य क्षयाति भेषजस्य सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। श्री सांब सदाशिवाय नमः। ध्यायामि ध्यानं समर्पयामि सद्योजातं प्रपद्यामि ध्यायामि सद्योजाताय वै नमो नमः। नवर्तकसिंहासनं समर्पयामि भवे भवेन पादयोः पाद्यं पाद्यं समर्पयामि अधिभवे भवस्व माम् अधिभवे भवस्व माम्। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि भवोद्भवाय नमः। मुखे शुद्धाचमनीयं समर्पयामि वामदेवाय नमः। स्नानम् ओहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरनाय चक्षसे यो वश्युपतमोरसस्तस्य भादयते हनः उषतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथाचनः। श्री सांब सदाशिवाय नमः। स्नानं समर्पयामि श्री सांब सदाशिवाय नमः। अथ पंचामृत स्नानम्। అమ్మా ఇప్పుడు ఈశ్వరుడికి పంచామృత స్నానం జరుగుతుంది. మనసులో ఏమీ పెట్టుకోకుండా ఓం నమ శివాయ అనే పంచాక్షరి మంత్రం జపిస్తూ ఆ ఈశ్వరుణ్ణి ముక్కుంటూ ఉన్నామమ్మా. ఓం ఆప్యాయస్వ సమేతుతే విశ్వతః సోమవృష్ణియం భవావాదస్య సంగతే. ఓం ఆప్యాయస్వ సమేతుతే విశ్వతః సోమవృష్ణియం भवावादस्य संगते सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः।
सद्योजातमूर्तये नमः समर्पयामि प्राणानन्दनं शुद्धाचमनीयं समर्पयामि अत दधिग्रावन्नो अगारुसञ्जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुंसितारिषत् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः वामदेवमूर्तये नमः दध्ना स्नपयामि ततः शुद्धोदकम् ॐ अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सांब श्री सदाशिवाय नमः अघोरमूर्तये नमः आज्यस्नानं समर्पयामि आज्यस्नानानन्तरं शुद्धोदकम् मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नस्तन्तोषधीः मधुरक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः सांब श्री सदाशिवाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषमूर्तये नमः मधुस्नानं समर्पयामि मधुस्नानानन्तरं शुद्धाचमनीयं समर्पयामि ॐ स्वादुः पावस्व दिव्याय जन्माने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पताय मधुमाहुम् अदाभ्यः ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ईशानमूर्तये नमः फलपञ्चामृतस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरनाय चक्षसे योगः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमावो यस्य क्षयाय जन्मथा आपो जनयथाचनः सांब श्री सदाशिवाय नमः फलपञ्चामृतस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि श्री परमेश्वरार्पणमस्तु ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मा शिवो मे सदा